श्री सांब सदाशिवाय नमः। श्री गणेशाय नमः। अथ प्रथमोऽध्यायः। सौनक उवाच। हे सूत महाप्राज्ञ सर्वसिद्धान्तवित्प्रभो आख्याहि मे कथासारं पुराणानां विशेषतः। सदाचारश्च सद्भक्तिर्विवेको वर्धते कथं सोऽविकारनिरासश्च सज्जनैः क्रियते कथं। जीवाश्चासुरतां प्राप्ताः प्रायो घोरे कला इह तस्य संशोधने किं हि विद्यते परमायनं। यदस्ति वस्तु परमं श्रेयसां श्रेय उत्तमं पावनं पावनानां च साधनं तद्वदाधुना। येन तत्साधनेनाशु शुध्यत्यात्मा विशेषतः शिवप्राप्तिर्भवेत्तात सदा निर्मलचेतसः। सूतोवाच। धन्यस्त्वं मुनिशार्दूल श्रवणप्रीतिलालसः अतो विचार्य सुधिया वस्मि शास्त्रं महोत्तमं। सर्वसिद्धान्तनिष्पन्नं भक्त्यादिकविवर्धनं शिवतोषकरं दिव्यं शृणुवत्स रसायनं। कालव्यालामहात्रास विध्वंसकरमुत्तमं शैवं पुराणं परमं शिवेनोक्तं पुरामुने। सनत्कुमारस्य मुने रूपदेशात् परादरात् व्यासेनोक्तं तु संक्षेपात् कलिजानं हिताय च। एतस्मादपरं किञ्चित् पुराणाच्छैव तो मुने न विद्यते मनःशुद्ध्यै कलिजानां विशेषतः। जन्मान्तरे भवेत् पुण्यं महद् यस्य सुधीमतः तस्य प्रीतिर्भवेत् तत्र महाभाग्यवतो मुने। एतच्छिवपुराणं हि परमं शास्त्रमुत्तमं शिवरूपं क्षितो ज्ञेयं सेवनीयं च सर्वथा। पठनाच्छ्रवणादस्य भक्तिमान् नरसत्तमः सद्यः शिवपदप्राप्तिं लभते सर्वसाधनात्। तस्मात् सर्वप्रयत्नेन काङ्क्षितं पठनं नृभिः तथास्य श्रवणं प्रेम्ण सर्वकामफलप्रदं। पुराणश्रवणाच्छम्भुर्निष्पापो जायते नरः भुक्त्वा भोगान् सुविपुलन् शिवलोकम् अवाप्नुयात्। राजसूयेन यत्पुण्यमग्निष्टोमस्सतेन च तत्पुण्यं लभते शम्भो कथाश्रवणमात्रतः। ये शृण्वन्ति मुने शैवं पुराणं शास्त्रमुत्तमं ते मनुष्या न मन्तव्या रुद्रा एव न संशयः। शृण्वतां तत्पुराणं हि तथा कीर्तयतां च तत् पादाम्बुजरजांस्येव तीर्थानि मुनयो विदुः। गन्तुं निःश्रेयसं स्थानं येभिवाञ्छन्ति देहिनः शैवं पुराणममलं भक्त्या शृण्वन्तु ते सदा। सदा श्रोतुं यद्यशक्तो भवेत् स मुनिसत्तमा नियतात्मा प्रतिदिनं शृणुयाद्वा मुहूर्तकं। यदि प्रतिदिनं श्रोतुम् अशक्तो मानवो भवेत् पुण्यमासादिषु मुने शृणुयाच्छिवपुराणकम्। मुहूर्तं वा तदर्धं वा तदर्धं वा क्षणं च वा ये शृण्वन्ति पुराणं तान् न तेषां दुर्गतिर्भवेत्। तत्पुराणं च शृण्वानः पुरुषो यो मुनीश्वर स निस्तरति संसारं दग्ध्वा कर्म महाटवीं। यत्पुण्यं सर्वदानेषु सर्वयज्ञेषु वा मुने शम्भुः पुराणश्रवणात् तत्फलं निश्चलं भवेत्। विशेषतः कलौ शैव पुराणश्रवणादृते परो धर्मो न पुंसां हि मुक्तिसाधनकृन्मुने। पुराणश्रवणं शम्भोर्नाम संकीर्तनं तथा कल्पद्रुमफलं सम्यक् मनुष्याणां न संशयः। कलो दुर्मेधसां पुंसां धर्माचारोज्झितात्मनं हिताय विदधे शम्भुः पुराणाख्यं सुधारसम्। एको जरामरस्याद्वै पिबन् एवामृतं पुमान् शम्भो कथामृतं कुर्यात् कुलम् एवाजरामरं। सदा सेव्या विशेषतः एतच्छिवपुराणस्य कथा परमपावनी। एतच्छिवपुराणस्य कथाश्रवणमात्रतः किं ब्रवीमि फलं तस्य शिवश्चित्तं समाश्रयेत्। 24 ग्रन्थोऽयं सप्तसंहितः भक्तित्रिकसुसम्पूर्णः शृणुयात् तं परादरात्। विद्वेश्वरसंहिताब्द्या द्वितीया रुद्रसंहिता तृतीया शतरुद्राक्षा कोटिरुद्रा चतुर्थिका पंचमी
पञ्चम्युमा संहितोक्ता षष्ठी कैलाससंहिता सप्तमी कालवायवीयाख्या सप्तैवं संहिता इह ससप्तसंहितं दिव्यं पुराणं शिवसंज्ञकं वरिवर्ति ब्रह्मतुल्यं सर्वोपरि गतिप्रदम् एतच्छिवपुराणं हि सप्तसंहितमादरात् परिपूर्णं पठेद्यस्तु सजीवन्मुक्त उच्यते पुमान् अज्ञानतस्तावत् भ्रमतेऽस्मिन् भवे मुने यावत् कर्णागतं नास्ति पुराणं सैवमुत्तमं किं श्रुतेर्बहुभिः शास्त्रैः पुराणैश्च भ्रमावहैः सैवं पुराणमेकं हि मुक्तिदानेन गर्जति एतच्छिवपुराणस्य कथा भवति यद्गृहे तीर्थभूतं हि तद्गेहं वसतां पापनाशनम् अश्वमेधसहस्राणि वाजपेयशतानि च कलं शिवपुराणस्य नार्हन्ति खलु षोडशीं तावत्सो प्रोच्यते पापी पापकुन्मुनिसत्तम यावच्छिवपुराणं हि न शृणोति सुभक्तितः गङ्गाद्या पुण्यनद्यश्च सप्तापुर्यो गया तथा एतच्छिवपुराणस्य समतां यान्ति न क्वचिति नित्यं शिवपुराणस्य श्लोकं श्लोकार्धमेव च स्वमुखेन पठेत् भक्त्या यदिच्छेत् परमां गतिम् एतच्छिवपुराणं यो वाचयेदर्थतो निशं पठेद्वा प्रीतितो नित्यं स पुण्यात्मा न संशयः अन्तकाले हि यश्चैनं शृणुयाद्भक्तितः सुप्रसन्नो महेशानः तस्मै यच्छति स्वं पदम् एतच्छिवपुराणं यः पूजयेन्नित्यमादरात् स भुक्त्येहाखिलान् कामान् अन्ते शिवपदं लभेत् एतच्छिवपुराणस्य कुर्वन्नित्यामतन्त्रितः पटवस्त्रादिना सम्यक् सत्कारं स सुखी सदा शैवं पुराणममलं शैव सर्वस्वमादरात् सेवनीयं प्रयत्नेन परत्रेह सुखेप्सुना चतुर्वर्गप्रदं शैवं पुराणममलं परं श्रोतव्यं सर्वदावृत्या पठितव्यं विशेषतः वेदेतिहासशास्त्रेषु परं श्रेयस्करं महत् शैवं पुराणं विज्ञेयं सर्वथा हि मुमुक्षुभिः शैवं पुराणमिदमात्मविदां वरिष्ठं सेव्यं सदा परमवस्तु सता समर्च्यं तापत्रयाभिशमनं सुखदं सदैव प्राणप्रियं विधिहरीशमुखामराणां वन्दे शिवपुराणं हि सर्वदाहं प्रसन्नधीः शिवः प्रसन्नतां यायात् दद्यात् स्वपदयोरतिम् इति श्रीस्कान्दे महापुराणे शिवपुराणमाहात्म्ये तन्महिमवर्णनं नाम प्रथमोऽध्यायः। श्रीशम्भ सदाशिवाय नमः।